Voltage ॐ पश्चिमे स्वाहा, पश्चिमे उत्तराधार। एवं वायुवे स्वाहा, वायुवे दक्षिणाधार। ॐ धर्माय नमः, ज्ञानाय नमः, वैरागनिसृज्याय नमः, महालक्ष्मी नमः। ॐ नमः गणेश विघ्नेश गिरिजानन्दन प्रभु मम विघ्न विनाशाय गुणाधिपते नमः। नमो गणेशाय स्वाहा। ॐ वक्रतुण्डाय स्वाहा, आसनाय स्वाहा, कार्तिकेश्वराय स्वाहा। ରାତ୍ରିରେ ହାତକୁ ଦିଅନ୍ତି ତା ଦିଅନ୍ତି। ହଉ, ଟିକେ ଟିକେ ଦିଅନ୍ତୁ। ଓം ନମୋ ଗଣେଶାୟ ସ୍ୱାହା। 8 ଥର ଦିଅନ୍ତୁ। ଓം ଏକଦନ୍ତାୟ ସ୍ୱାହା, ବିଘ୍ନନାଶନାୟ ସ୍ୱାହା, ବିଘ୍ନକାରକାୟ ସ୍ୱାହା, ନମୋ ଗଣେଶାୟ ସ୍ୱାହା। ଓଁ ଗଣପତୟେ ସ୍ୱାହା, ଓଁ ଗଣପତୟେ ସ୍ୱାହା, ନମୋ ଗଣେଶାୟ ସ୍ୱାହା। तद विष्णु परम पद सदा पश्यन्ति सूर्यभ्यो देवी चक्राद श्री जगन्नाथ देवाय स्वाहा। ओम बलभद्र देवाय स्वाहा, सुदर्शन सुभद्रा देवी स्वाहा, सुदर्शन चक्राय स्वाहा। तन्मये पुण्यकबिम्बाननं बलभद्र नेत्रजुगलं कारुण्यवारानिधि भक्तान् सकलार्तिनाशन करो হে চিন্তার্তি চিন্তামণি বন্দে শ্রী পুরুষোত্তম প্রতিদিন নীলাদ্রি চূড়ামণি। एकदन्त महाकायं कपिलं गजकर्णं लम्बोदरस्तविकट विघ्नराज नमस्तुते। ॐ धेनुर्वत्सा प्रयुक्ता वृषगजतुरगा दक्षिणा वर्तवह्नी दिव्य स्त्री पूर्णकुम्भादिजप्रगणिका पुष्पमाला पताका सद्यं वत्समृतमादधि मधुरदत्तं काञ्चनं शुक्लध्यानं मुक्तामाणिकलाजा सुखविकलकुळा कुर्वन्तु ते मङ्गलं। नमो गणेशाय। ॐ कलश देवताभ्यो जगन्नाथ देवताभ्यो देवताभ्यो चरणाभित्यर्थे नमो गणेशाय पुष्पाञ्जलि समर्पयामि। त्वमेव मातास्य पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं देव देव। नमो गणेशाय। पादतल शिरताल पादं सकल व्याधि खंडनार्थ परिवार सुखिनार्थे विद्या उदय प्रभु नारायण आशीर्वाद कल्याण सर्वे नवग्रह एकादशस्था फलदान बस आशीर्वाद दीजिए, भावना आशीर्वाद। भाउजू, मुंड्यावर बस। आशीर्वाद। मुंड्यावर बस। चावला पडू। ଆସ, ଆଶୀର୍ବାଦ। ଆସ, ଚାଉଳ। ଅଳ୍ପ ବ୍ୟାଧିହରଂ ଶଶିବଳକରଂ ଭମେଶ ଶତ୍ରୁହରଂ ବୁଦ୍ଧିକରଂ ଗୁରୁ ଶୁଭକରଂ ଶୁକ୍ରସ୍ୟ ପ୍ରଜ୍ଞାବଳଂ ଶନି ଶକ୍ତିଙ୍କର ରାହୁ ଶୁଭକରଂ କେତୁସ୍ୟ ପ୍ରଜ୍ଞାବଳଂ ଏତେ ଗ୍ରହଗଣ କରନ୍ତୁ କୁଶଳଂ ଚିରଜୀବିତಂ ଭବ ଜୀବେ ଦ୍ୱିତୀୟ ଧନଦାନ ଏବଂ ସୁଧାଫଲାଭନ ପଞ୍ଚକେଶୁ ଜାମିତ୍ର ସଂସ୍थे ବିଫଳାଞ୍ଚ ଲକ୍ଷ୍ମୀ ଏକାଦଶସ୍ଥା ଫଳଦାହନ୍ତ ପାଦଥଳ ଶିରପର୍ଯ୍ୟନ୍ତ ସକଳ ବ୍ୟାଧି ଖନନାଥ ସର୍ବେ ନବ ଏକାଦଶସ୍ଥା ଫଳଦାହନ୍ତ ଶୁଭಂ ଭବନ୍ତୁ, ଶୁଭಂ ଭବନ୍ତୁ। ଆଶୀର୍ବାଦ ସର୍ବାଗ୍ର ଏକାଦଶସ୍ଥା ଫଳଦାହନ୍ତ ବା ବଟୁଟା କାଟି ଦଉଛି, ବଟୁଟା କାଟି। ହଉ, ଏଇ ଚୂଡ଼ା ଆଣିଲୁ ନା? ନେ, କାଟି ଦେଇକି ଆସ। ଗୋଟେ ଦୀପ ଜଳୁଛି। ହଁ। ହଁ, ଦୀପ ଜଳେଇବ। ନନା ନେଇକି ଆଇଟମଟା ଚଳି ଆସିବ। ସାନ ଯିବ। ହଁ, ସାତ ଏଇ ନେଇ ହଁ। ହେଲା, ବହେ ଦିকে ରହିଛି। ଝିଅଟା ଖାଏ, ଝିଅଟା କୋଉଠି ଅଛି? ଯାହା।